ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ तृतीयोऽध्यायः। उद्धव उवाच ततः स आगत्य पुरं स्वपितरो चिकीर्षया शम्बलदेव संयुतः निपात्य तुङ्गाद्रिपुयूधनाथं हदं व्यकर्षद्वः सुमोजसोर्व्याम् सान्दीपने सकृत् प्रोक्तं ब्रह्माधीत्य सविस्तरं तस्मै प्रदाद्वरं पुत्रं मृदं पञ्चजनोदरात् समाहुधा भीष्मककन्यया ये श्रियः सवर्णेन भूयूषयैषां गान्धर्ववृत्त्यामिषदां स्वभागं जह्रे पदं मूर्ध्नि ददत्सु पर्णका कगुत्मदोऽभिधनसोदमित्वा स्वयंवरे नाग्नचिति मुहावा अतद्भक्नमानापि दग्ध्यदोज्ञान् जग्ने क्षतशस्त्रभृदश्वस्वक्रैः प्रियं प्रभुर्ग्राम्य इव प्रियाय विधिस्तुरादत्यत्वरुं यथर्थे वज्राद्रवत्तं सगणोरुषान्तः क्रीडामृगो नूनमयं वधूनां सुधं मृदेखं वपुषा ग्रसन्तं दृष्ट्वा सुनाभोन्मदिदं दरित्र्या आमन्त्रितस्ततनयाय शेषं दत्त्वा तदन्तपुरमाविवेश तत्राहृतास्ता नरदेवकन्याः कुजेन दृष्ट्वा कनिमार्तबन्धुम् उद्धाय सद्यो गृहृषु प्रहर्ष व्रीडानुरागप्रकितावलोकैः आसामुहूर्त एकस्मिन्नागारेषु योषितां सविधं जृघेण पाणिननुरूपस्वमाययाः तास्वपत्यान्यज्जनयद्धां मतुल्यानि सर्वतः एकैककस्यां दश दश विभूभूषयां कालमागद्धशाल्वादीनं नीकेरुन्ददपुरम् आजीघनत् स्वयं दिव्यं स्वपुंसां तेज आतिशत् शम्बरं द्विविधं बाणं मुरं बल्वलमेव च अन्याश्च दन्तवक्त्राधीन् अनवधीताश्च घातयत् अथ ते भातृपुत्राणां पक्षयोपतितान् नृपान् चचाल भूपुरुषक्षेत्रं येषामापततां बलैः सकर्णदुःशासनसौबलानां कुमन्त्रपाकेन हतः श्रियायुषं सुयोधनं सानुचरं शयानं भग्नोरुमूर्व्यां नननन्दन पश्यन् कियान् भुवोऽयं क्षपितोरुभारो यद्रोण भीष्मार्जुन भीममूलैः अष्टादशाक्षौहिणिको मदं शैर् आस्ते बलं दुर्विशकं यदूनां मिथो यदैषां भविता विवादो मध्वामदाताम्रविलोचनानां नैषां वधोपाय इयानतोऽन्यो मय्युध्यतेन्दर्ददते स्वयं स्म एवं सञ्चित्य भगवान् स्वराज्ये स्थाप्य धर्मजं नन्दयामास सुहृद् साधूनां वर्त्म उत्तरायां धृतः पुरोर्वंशस्वाध्वभिमन्युनु स वै द्रौण्यस्त्रसञ्छिन्नः पुनर्भगवता धृतः अयाजद्धर्मसुतम् ईश्वमे धैस्त्रिभिर्विभुः सोऽपि क्ष्मामनुजैरक्षन् रेमे कृष्णमनुव्रतः भगवानपि विश्वात्मा लोकवेदपथानुकः कामांसि सेवे द्वार्वत्याम् असक्ता साङ्ख्यमास्तिदः स्निग्धस्मिदावलोकेन वाजापीयुषकल्पया चरित्रेणानवद्येन श्रीनिकेतेन चात्मनाम् इमं लोकममुं चैव रमयन् सुतरां यदून् रेमे क्षणदया दत्त क्षणस्त्री क्षणसौहृदः तस्यैवं रममाणस्य संवत्सरगणान् बहून् गृहमेधेषु योगेषु विरागः समजायत दैवाधीनेषु कामेषु दैवाधीनः स्वयं पुमान् को विसृम्भेद योगेन
योगेश्वरमनुव्रतः पुर्यां कदाचित् क्रीडद्भिर् अद्भुतभोजकुमारकैः कोपितामुनयः सेपुर्भगवन्मदकोविदाः तदकदिप्पयैर्मासैर् विष्णिग्भोजान्दकादयः ययुप्रभासं संहृष्टा रथैर्देव विमोहिताः तत्र स्नात्वा पितॄन् देवान् ऋषिं चैव तदम्बसाम् तर्पयत्पित्तादविप्रेभ्यो गावो बहुगुणा ददुः हिरण्यं रजतं शय्यां वासांस्यजिनकळम्बरान् यानं रथानि भान् कन्यां धरां वृत्तिकरीमपि अन्नं चोरुरसं तेभ्यो दत्त्वा भगवदर्पणं गोविप्रार्थास्तवत्शूराः प्रणेमुर्भुवि मूर्धभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धव संवादे तृतीयोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरो भगवन् नमस्ते।